अस्याम ईपीजी पाठशालायां भवतां सनेषां स्वागतम्। मम नाम डॉक्टर रामानुज उपाध्यायः। साम्प्रतमहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे सहायकाचार्यः अस्मि। अद्य अस्मिन् ब्राह्मणविषयके पत्रे अद्य शतपथब्राह्मणान्तर्गता विश्वरूपवधाख्यायिका अथ च शतपथब्राह्मणस्य परिचयः इति विषयम् अङ्गीकृत्य वयं चर्चां कुर्मः। मान्याः, इदं जानन्त्येव भवन्तः यत् अस्माकं वेदाः न केवलम् अस्माकं भारतीयानां कृते एव अपितु विश्वस्य कृते, समस्तजगतः कृते वा कमनीयकल्पद्रुमरूपेण अक्षयनिधिरूपेण वा इति चत्वारो वेदाः विराजन्ते। तत्र ब्राह्मणभागानामपि वेदत्वम् अस्ति इति आचार्याणां संकेतः। यतो हि मन्त्रब्राह्मणयोर्वेदनामधेयं, तेन ब्राह्मणभागानामपि वेदत्वं सुतरां सिद्ध्यति। अत्र ब्राह्मणपदस्य अयम् अभिप्रायः यत् लोके ब्राह्मणः ब्राह्मणम् इति पदद्वयं श्रूयते। तत्र ब्राह्मणः इति पुल्लिङ्गः जातिवाचकः, ब्राह्मणम् इति ग्रन्थवाचकः। तत्र ग्रन्थवाचके अस्मिन् ब्राह्मणे अथवा ग्रन्थवाचकस्य ब्राह्मणभागस्य परिचयः अत्र प्रस्तूयते। ब्राह्मणभागे बहुविधाः विषयाः निरूपिताः सन्ति। तत्र प्राथम्येन शतपथब्राह्मणस्य परिचयः, शतपथशब्दस्य निरुक्तिः, निर्वचनं वा, तत्र विश्वरूपवधस्य आख्यायिका इति विषयम् उद्दिश्य किञ्चित् प्रस्तूयते। ब्राह्मणग्रन्थेषु बहुविधाः विषयाः सम्प्राप्यन्ते, यथा हेतुर्निर्वचनं, निन्दा, प्रशंसा, संशयो, विधिः, परक्रियापुराकल्पो, व्यवधारणकल्पना, उपमानं दशैते तु विधयो ब्राह्मणस्य तु। एषु विषयेषु पुराकल्पशब्दस्य तात्पर्यम् आख्यानम् अस्ति। अर्थात् पुराकल्पशब्दे आख्यानस्य अन्तर्भावो जायते। तेन ब्राह्मणग्रन्थेषु विविधानि उपाख्यानानि वर्णितानि सन्ति। तत्र ब्राह्मणग्रन्थेषु यज्ञकाले विधीयमानानां कर्मणां विधीनां वा समर्थने केषाञ्चित् प्राचीन आख्यानानां वर्णनम् उपलभ्यते। तेषु आख्यानेषु विश्वरूपस्य आख्यानम् इह प्रस्तूयते। तत्रादौ शतपथब्राह्मणस्य परिचयो महत्त्वं चेति विषयम् आदाय किञ्चिदुच्यते। इदं ब्राह्मणं शुक्लयजुर्वेदेन सम्बद्धमस्ति। तत्रापि शुक्लयजुर्वेदे ब्राह्मणद्वयम् उपलभ्यते, काण्वशतपथं, माध्यन्दिनशतपथं चेति। अत्र केवलं माध्यन्दिनशतपथब्राह्मणस्यैव परिचयः प्रस्तूयते। इतः प्राक् अस्य ब्राह्मणस्य नाम शतपथब्राह्मणम् अस्ति इत्यत्र किं कारणं, शतपथशब्दस्य को हि अर्थः इति वच्मि। इदं ब्राह्मणम् अत्र शतं पन्थानो मार्गाः नाम अध्यायाः यस्य तच्छतपथम् इति श्रीधरशर्मणा शतपथोपोद्घाते उक्तं। तेनात्र 100 अध्यायाः विलसन्ति, 14 काण्डानि, 68 प्रपाठकाश्च सन्ति। अथ च 24,670 संख्याकानि कंडिकानि सन्ति। केषाञ्चित् आचार्याणां मते ऐतरेय, तैत्तिरीय, सांख्यायनादि विविध ब्राह्मण ग्रन्थानां नामकरणस्य गवेषणानन्तरम् इदं ज्ञायते यत् सम्बद्धस्य शाखाविशेषस्य
नाम्ना अपि ग्रन्थानां नामकरणं बभूव इति। सम्भवतः शुक्लयजुर्वेदस्य वाजसेनेयीसंहितासम्बद्धानाम् आचार्याणां कापि शतपथी नाम्नी इति शाखा पूर्वम् आसीत्, या च यज्ञसम्बन्धिनां विविधविधानानां सम्पादनम् अकरोत्। यतोहि साम्प्रतं भारते विशेषतः असमप्रदेशे ओडिशाप्रदेशे च व्यवह्रियमाणं शतपथी इति उपनाम सम्भवतः शतपथीशाखावलम्बिनाम् आचार्याणां वंशपरम्परायाः कश्चन सङ्केतः अस्ति, अथवा एतेषां कुले शतपथब्राह्मणस्य विशेषाध्ययनात् येषाम् उपनाम शतपथी इति स्यात्। विषयेऽस्मिन् आचार्यपाणिनिसूत्रमपि प्रमाणतां भजते। कृतोक्तादिवसूत्रान्तात् ठक् अनेन सूत्रेण शिकन् प्रत्ययो भवति, यथा शतपथम् अधीते इति शतपथिकः, एवमेव षष्ठीपथम् अधीते इति षष्ठीपथिकः। एवमेव निश्चीयते यत् शतपथब्राह्मणस्य अध्ययनविशेषादेव उपनामरूपेण शतपथी आदिशब्दानां प्रयोगः समवलोक्यते। शतपथी नाम्नी काचित् शाखा इतः पूर्वं नासीत् इति निश्चयो जातः, यतोहि अस्याः शाखायाः नाम कुत्रापि नैव श्रूयते। अस्तु, पाश्चात्यविद्वत्सु शतपथब्राह्मणस्य प्राचीनतायाः विषये मतवैभिन्नं दृश्यते। यथा डॉक्टर वागर नागेल महोदयानां मते शतपथब्राह्मणम् अर्वाचीनमस्ति, तैत्तिरीयब्राह्मणञ्च प्राचीनमिति। संस्कृतगद्येतिहासाय प्राचीनगद्यस्य उदाहरणं ददता ओल्डनबर्गमहोदयेन तैत्तिरीयं ब्राह्मणम् उद्धृतं, परञ्च डॉक्टर कीथ महोदयः शतपथब्राह्मणमेव अन्यब्राह्मणानाम् अपेक्षया प्राचीनतरं स्वीकरोति। तेन शतपथस्य प्राचीनत्वे न हि कश्चन सन्देहः। अस्तु, अस्माकं परम्परायां तु नायं कलहः। अस्मत्कृते तु ब्राह्मणानि नित्यानि अपौरुषेयानि सन्ति। अनेन हेतुना अत्र प्राचीनार्वाचीनयोर्विषये कश्चन प्रश्नः एव न उदेति। शतपथब्राह्मणस्य प्रवक्ता महर्षि याज्ञवल्क्यः अस्तीति आचार्याणां सिद्धान्तः। शतपथब्राह्मणस्य अन्ते विषयेऽस्मिन् एकं वचनं सम्प्राप्यते, यथा आदित्यानीमानि शुक्लानि यजोंसि वाजसनेयेन याज्ञवल्क्येन आख्यायन्ते इत्येव प्रमाणभूतमस्ति। अत्रत्य वाजसनेय इति विशेषणपदेन इदं ज्ञायते यत् अस्य पितुर्नाम वाजसनेः आसीत्। शब्दस्यास्य अर्थं कुर्वता आचार्यसायणेन प्रोक्तं वाजम् अन्नं सनिर्दानं यस्य स वाजसनेः, तस्य वाजसनेः अपत्यं वाजसनेयो याज्ञवल्क्यः। अर्थात् याज्ञवल्क्यस्य पिता वाजसनेः महान् अन्नदाता आसीत् इति प्रतीतिर्जायते। विविधपुराणानाम् अनुसन्धानेन इदं ज्ञातं भवति यदस्य याज्ञवल्क्यस्य पितुः नाम देवरात् अपि आसीत्, परञ्च एतदपि नाम वाजसनेः एव अस्ति। अर्थात् नामान्तरे भिन्नेपि देवरातवाजसन्योः न हि कश्चन भेदः इति। अस्य मातुश्च नाम सुनन्दा आसीत्। बृहदारण्यकोपनिषदानुसारेण याज्ञवल्क्यस्य द्वे पत्न्यौ आस्ताम्, मैत्रेयी कात्यायनी च। महाभारतवचनेन इदं ज्ञायते यत् सूर्यम् आराध्य तत्कृपया शतपथब्राह्मणम् अयं रचयामास, अथ च शताधिकान् शिष्यान् अपि पाठयामास। तद्यथा ततः शतपथं कृत्स्नं सरहस्यं ससङ्ग्रहं चक्रे सपरिशेषञ्च हर्षेण परमेण च कृत्वा चाध्ययनं तेषां शिष्याणां शतमुत्तमम्। अस्तु, इदानीं शतपथब्राह्मणस्य उच्चारणप्रक्रियाविषये किञ्चिदुच्यते। अस्मिन् ब्राह्मणे स्वराङ्कनपद्धतिरपि दृश्यते। सिद्धान्ततः अवलोकनेन इदं ज्ञायते यत् शतपथं तैत्तिरीयञ्च विहाय अन्यत्र कस्मिन्नपि ब्राह्मणग्रन्थे स्वराङ्कनपद्धतिः नैव दृश्यते। यथा अन्यवेदानाम् अपेक्षया शुक्लयजुर्वेदस्य उच्चारणपद्धतिः काचित् भिन्ना एव, तथैव शतपथब्राह्मणस्यापि उच्चारणपद्धतिः अत्र वैशिष्ट्यम् आवहति। उदाहरणार्थम् इह केचन सामान्यनियमाः
प्रस्तूयन्ते। तद्यथा शुक्लयजुर्वेदे संहिताविषये पदादियकारस्य जकारोच्चारणं भवति, तथैव ब्राह्मणस्य अध्ययनेपि पदादियकारस्य जकारोच्चारणं क्रियते। मूर्धन्यषकारस्य स्थाने खकारः उच्चार्यते। अनुस्वारस्य गुङ्काररूपेणोच्चारणं भवति। पदादिवकारस्य द्वित्वविधानं व इति रूपेण जायते, यथा वायवस्थ। रेफस्य उच्चारणम् एकारघटितत्वेनैव भवति, यथा सहस्रशीर्षा इत्यस्य स्थाने सहस्रशीरेखा इत्युच्चारणं भवति। इति च सामान्यनियमाः अत्र वर्णिताः सन्ति। स्वरदृष्ट्या अत्र स्वरितस्वरस्य अभावो दृश्यते, तेन उदात्तानुदात्तौ एव स्वरौ अत्र भवतः। अत्र इदमप्यवधेयं यत् उच्चारणविषये ये च नियमाः संहितायां सन्ति, ते एव नियमाः ब्राह्मणाध्ययनेऽपि अस्ति इति वैशिष्ट्यमस्ति। अस्मिन् शतपथब्राह्मणे प्रथमकाण्डादारभ्य 14 यावत् विविधयागानां सहेतुकं विवेचनम् अत्र वर्णते। अत्र च त्रिगुणात्मिका शैली प्रवर्तते। इयञ्च शैली नान्यत्र क्वचित् अन्यब्राह्मणग्रन्थेषु अवलोक्यते। इयं त्रिगुणात्मिका शैली एवमस्ति: प्रथमा विधिरूपा, द्वितीया कारणरूपा, तृतीया निर्णयरूपा च अस्ति। उदाहरणेन इदं स्पष्टं करिष्यते। यथा अप उपस्पृशति इत्यत्र विधिरूपा शैली वर्तते, तद् यद् उपस्पृशति इत्यत्र कारणरूपा शैली वर्तते, तस्माद् वा अप उपस्पृशति इत्यत्र निर्णयरूपा शैली वर्तते। ब्राह्मणे अत्र यानि विधिवाक्यानि सन्ति, तेषां समेषां विधिवाक्यानाम् एक एव प्रयोजनम् अप्रवृत्तस्य पुरुषस्य प्रवर्तनम् अथ च अज्ञातार्थस्य ज्ञापनम्। तत्र अप्रवृत्तस्य प्रवर्तनं केवलं विधिवाक्येन सम्भवं नास्ति। तत्र कस्मै प्रयोजनाय अहम् इदं कर्म कुर्याम, अथ च अस्य किं फलमिति एतत् सर्वं विचार्य जनाः लौकिकालौकिकोपायभूतेषु कर्मसु प्रवृत्तो भवन्ति। अत एव विधिवाक्यैः सह अर्थवादवाक्यानि अपि तत्तत् स्थलेषु पठितानि सन्ति। विषये साक्षादेव अस्मिन् ब्राह्मणे विधिवाक्येन साकम् अनुपदमेव कारणरूपा प्रयोजनरूपा वा शैली वर्णिता अस्ति। एवमिह निश्चीयते यत् यज्ञीयपदार्थानां वैज्ञानिकरीत्या विवेचनपुरस्सरं यज्ञादीनां विधानं विस्तरेण वर्णितमस्ति। अतएव वेदचतुष्टयमन्त्राणां कर्मसु विनियोजकः कर्मविधायको नानाविधेतिहासाख्यानबहुलो ज्ञानविज्ञानपूर्णो भागः ब्राह्मणभागः इति लक्षणं महामहोपाध्यायैः आचार्यविद्याधरवर्यैः कृतम्। एतस्मिन् लक्षणे सर्वेऽपि विषयाः अत्र समायान्ति। महर्षिकात्यायनेनापि अस्य स्वरूपनिर्णयप्रसङ्गे एवमुक्तं: विधिनिन्दाप्रशंसाध्यात्मम् अधिदैवतम् अधिभूतम् अनुवचनं परकृतिः पुराकल्पसृष्टिरिति ब्राह्मणम्। उपर्युक्तविधि निन्दादिसृष्ट्यन्त सर्वेषां विषयाणां विस्तृतं विवेचनम् अत्र विहितमस्ति। आचार्यवाचस्पतिमिश्रेणपि यत् स्वरूपं ब्राह्मणस्य निरूपितं तदपि भवताम् अध्ययनसौकर्यार्थम् इह उच्यते। नैरुक्त्यं यस्य मन्त्रस्य विनियोगः प्रयोजनं प्रतिष्ठानं विधिश्चैव ब्राह्मणं तदिहोच्यते इत्येवं याज्ञवल्क्यस्य ब्राह्मणस्य तु लक्षणम्। अनेन वचनेन शतपथब्राह्मणे एतानि 4 तत्त्वानि विशेषरूपेण प्रतिपादितानि सन्ति। तानि च तत्त्वानि निर्वचनं, विनियोगः, प्रतिष्ठानं। प्रतिष्ठानम् इत्यस्य तात्पर्यम् अर्थवादः अथ च विधिः। अस्मिन् ब्राह्मणे इतिहासः, पुराणं, विद्या, उपनिषदः, श्लोकाः, सूत्राणि, अनुव्याख्यानानि, व्याख्यानानि च यथायथं वर्णितानि सन्ति। एतेषां वर्णविषयाणां संक्षेपेणैव परिचयं प्रदाय ग्रन्थस्यास्य भाष्यकाराणां विषयेऽपि किञ्चिदुच्यते। प्राधान्येन अस्य ब्राह्मणस्य भाष्यकाराः श्रीहरिस्वामिवर्याः, श्रद्धेयाः श्रीसायणाचार्याः, विज्ञानभाष्यकर्तारः श्रीमोतीलालशास्त्रिवर्याश्च सन्ति। ग्रन्थस्यास्य परिचयप्रसङ्गेन महत्त्वमपि तत्तत् स्थलेषु मयोदीरितं साररूपेण। अनन्तरं ममायं मूलविषयः आख्यानमिति तदुद्दिश्य किञ्चिद् विचार्यते। अस्मिन् शतपथब्राह्मणे
बहुविधानि आख्यानानि सन्ति, यथा विश्वरूपबधरूप आख्यायिका, वामनावताररूपाख्यायिका, विदेथ माधवरूपा, वृत्रासुरबधरूपा, मनुमत्स्यरूपा, वास्तव्यरुद्राख्यायिकादयश्च बाहुल्येन विख्याताः सन्ति। एतासु आख्यायिकासु अत्र विशेषरूपेण त्वष्टुपुत्रस्य विश्वरूपस्यैव आख्यायिका प्रस्तूयते। तेन अत्र विचार्यते यत् आख्यानस्य किं स्वरूपं। व्याकरणरीत्या आङ् उपसर्गपूर्वक ख्या प्रकथने इति धातोः लुट् प्रत्ययकृते आख्यानम् इति रूपं सिद्धं भवति। शब्दकल्पद्रुमानुसारेण आख्यानस्य अर्थः कथनं भवति। अन्येष्वपि कोशग्रन्थेषु अयमेव अर्थः प्रसिद्धः। साहित्यदर्पणकारेण आख्यानं पूर्ववृत्तोक्तिः इति उक्तम्। एतत् सर्वं विज्ञाय आकलय्य च निष्कर्षतः एवमेव वक्तुं शक्यते यत् जनेभ्यः किमपि विशिष्टमुपदेष्टुं कथाव्याजेन तत्फलाफलविवेचनपुरस्सरं निर्दिष्टकर्मणि प्रवृत्त्यर्थञ्च किमप्यनुकथनमेव आख्यानम्। एतादृशानि आख्यानानि सुहृत्संहितोपदेशान्तर्गतानि भवन्ति। यथा लोके कश्चन जनः स्वमित्रं सुहृद्भावेन तत्कल्याणभावनया वा किमपि उपदिशति यत् भूमित्र त्वया एतद् नैव कर्तव्यम्, एतस्य फलम् असाधु, एकेन जनेन एवमेव कृतं, तस्य महती क्षतिः जाता, अतस्त्वया एतन्नैवाचरणीयं, यथा अहं वच्मि तथैव त्वया कर्तव्यम्। एतस्य कर्मणः किमपि विशिष्टमेव फलम्। एतत् सर्वं लाभालाभो विज्ञाय स च श्रोता सुहृत्सम्मतमेव वचनम् अनुपालयति, येन सुपथा स्वजीवनं नयति। एवं प्रकारेण बहुविधानि आख्यानानि वर्णितानि सन्ति। येषु आख्यानेषु कानिचन ऐतिहासिकानि, नैतिकानि, सृष्टित्पत्तिसम्बन्धीनि, सामाजिकानि, यज्ञसम्बन्धीनि, राजनैतिकानि च सन्ति। तत्तत्स्थलेषु ब्राह्मणग्रन्थेषु एतानि सर्वाण्यपि विवेचितानि सन्ति। अत्र प्रयुज्यमानं विश्वरूपाख्यानमपि नैतिक आख्यानेषु अन्तर्गतमस्ति। नैतिक आख्यानेषु नैतिकशिक्षाणाम् उपदेशः प्राधान्येन विवेचितो भवति। साम्प्रतं नैतिकशिक्षायाः सर्वत्र ह्रासः समवलोक्यते। अस्माकं भारते तु कुत्रचित् नैतिकशिक्षायाः पाठ्यक्रमो निर्धार्यते, क्वचिच्च अध्यापकैः पाठ्यते विद्यालयेषु। वस्तुतः नैतिकादर्शभूता गुणाः अनुपालनीया एव भवन्ति, न तु शिक्षणीयाः। अर्थात् आचरणेनैव एते नैतिकगुणाः जनेषु आयान्ति। अतएव मनुना उक्तम् एतद्देशप्रसूतस्य सकाशादग्रजन्मनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः। अर्थात् स्वाचरणेनैव इयं शिक्षा अन्येषु संक्रांता भवति, न केवलं व्याख्यानेन, परञ्च सर्वत्र अस्या अभावो दृश्यते। अयं तु युगधर्मो हि वर्तते, कस्य दूषणम् इति वचनमेव सन्तोषाय कल्पते। अस्मिन् विश्वरूपाख्यानेऽपि विविधाः सन्देशाः नैतिकादर्शभूत गुणाश्च उपदिष्टाः सन्ति। एतच्च सर्वं मूलमन्त्रपाठस्य व्याख्याक्रमे विवेचयिष्यते। तदित्थं इह आख्यानस्य स्वरूपम्, आख्यानानां प्रकारं, महत्त्वञ्च यथामति प्रतिपाद्य शतपथब्राह्मणोक्त आख्यानस्य मूलपाठपुरस्सरं तस्य व्याख्या सरलया गिरा संस्कृतेन क्रियते। यद्यप्यत्र सायणभाष्यम् अस्ति, परञ्च सायणभाष्यस्यापि सारः सारल्येन भवतां कृते प्रस्तूयते। इदानीं मूलपाठः क्रियते। त्वष्टुरेह वै पुत्रः त्रिशीर्षा षडक्ष आस, तस्य त्रीण्येव मुखान्यासुः, तद्देवं रूप आस, तस्माद् विश्वरूपो नाम। तस्य सोमपानमेवैकं मुखमास, सुरापानमेकमन्यस्या अशनायैकं तमिन्द्रो दिद्वेष, तस्य तानि शीर्षाणि प्रचिच्छेद। अनयोः कण्डिकयोः व्याख्या क्रियते। इदम् उपाख्यानं शतपथब्राह्मणग्रन्थस्य प्रथमकाण्डस्य षष्ठाध्यायस्य तृतीयं ब्राह्मणम् अस्ति। अस्मिन् तृतीये ब्राह्मणे 41 कण्डिकाः सन्ति, परञ्च इदम् उपाख्यानम् आदितः आरभ्य 21 कण्डिकापर्यन्तम् अस्ति। अतोऽत्र एतासामेव 21 कण्डिकानां संस्कृतेन व्याख्या क्रियते। अत्यन्तं सरलया गिरा प्रस्तूयते। पुरा किल त्वष्टुः एकः पुत्रः आसीत्। अत्र जिज्ञासा जायते यत् पूर्वं तावत् त्वष्टा कः आसीत्
एकः त्वष्टा तु देवानां शिल्पी आसीत् इति वेदानाम् अनुसन्धानेन ज्ञायते। अर्थात् कश्चन देवविशेषस्य आसीत्, परञ्चात्र अर्थबोधाय त्वष्टापदस्य निर्वचनम् अपि आवश्यकम् इति मत्वा निरुक्तग्रन्थम् आधारीकृत्य व्युत्पत्तिः क्रियते। त्वष्टा तूर्णमश्नुते इति नैरुक्ताः त्विषैर्वा दीप्तिकर्मणः त्वक्षतैर्वा स्यात् करोति कर्मणः इति महर्षि यास्केन उक्तम्। अत्र तूर्णम् अश्नुते इति व्युत्पत्त्या त्वष्टा शब्दस्य अर्थः वायुः, अथवा दीप्त्यर्थकात् त्विष धातोः तृण प्रत्यये सति त्वष्टीति पदं वह्निबोधकमपि अस्ति। एकः करोत्यर्थक त्वक्षधातोर्त्वष्टीति पदं निष्पद्यते, स चायं देवः पृथिवीस्थानीयदेवतासु परिगण्यते। तत्रत्य व्याख्यानुसारेण वायो विद्युतोर्वा त्वष्टीति संज्ञा इति भाष्यकाराणाम् आशयः। एकस्मिन् मन्त्रे अयं त्वष्टा देवशिल्पी अस्ति, पात्रनिर्माणविषयान् वेत्ति जानाति, परञ्च अत्रत्य त्वष्टापदम् एतेभ्यः सर्वेभ्यः अर्थेभ्यः पृथक् एव अस्ति इति अवगन्तव्यम्। तत्तन्मन्त्रे प्रसंगानुसारम् अर्थो ज्ञेयः। इदम् उपाख्यानं प्रकारान्तरेण श्रीमद्भागवतेऽपि प्रसिद्धम् अस्ति। तत्र कश्यपस्य भार्या अदितिः आसीत्। अस्याः 12 पुत्राः आसन्। विवस्वान् नर्यमा पूषा त्वष्टाथ सविता भगः, धाता विधातु वरुणो मित्रः शक्र उरुक्रमः। अत्र इदमप्यवगन्तव्यं यत् कश्यपस्य 2 भार्ये स्तः, दितिः अदितिश्च। दितेः दैत्याः जाताः, अदितेः एते 12 आदित्याश्च। एतेषु त्वष्टा अपि अस्ति। त्वष्टुः पत्नी दैत्यकन्या रचना आसीत्। तस्य 2 पुत्रौ आस्ताम्, सन्निवेशः विश्वरूपश्च। इदम् उपाख्यानं श्रीमद्भागवते वर्णितमस्ति। अस्य संकेतः शतपथब्राह्मणे नास्ति। दैत्यकुलोत्पन्नया भार्यया सह सम्बन्धत्वात् अस्य त्वष्टुः आसुरत्वं द्योतितं भवति इत्यहं जाने। अयमेव विश्वरूपः इन्द्राय नारायणकवचम् उपदिदेश, येन देवाः पुनः राज्यलक्ष्मीं प्राप्तवन्तः। इदानीं विश्वरूपविषये ब्राह्मणोक्तवचनम् आधारीकृत्य किञ्चिदुच्यते। एतत्तु ज्ञातमेव भवद्भिः यत् त्वष्टुः पुत्रस्य नाम विश्वरूपः आसीत्। विश्वरूपस्य 3 शिरांसि 6 च नेत्राणि आसन्, मुखान्यपि 3 आसन्। यथा चतुर्मुखो ब्रह्मा भवति तथैव त्रिमुखोऽयं विश्वरूपः आसीत्। एकेन मुखेन सः सोमपानं करोति स्म, अपरेण मुखेन सुरां पिबति स्म, अथ च तृतीयेन मुखेन सः भोजनं करोति स्म। एवं बहुरूपत्वात् अस्य विश्वरूप इति संज्ञा जाता। तथा च उक्तं सायणाचार्येण स्वभाष्ये अयमुक्तरीत्या बहुरूपः अतः स विश्वरूपः इति अन्वर्थनामा अभूत्। एतं विश्वरूपं दृष्ट्वा इन्द्रः द्वेषम् अकरोत्। द्वेषस्य इदमेव कारणम् आसीत् यत् अयं विश्वरूपः प्रत्यक्षरूपेण तु देवैः सह आसीत्, परञ्च परोक्षरूपेण असुराणां साहाय्यं कुर्वन् आसीत् इति वचनं शतपथब्राह्मणे नास्ति। श्रीमद्भागवते विश्वरूपस्वरूपविषये एवमेव प्रोक्तमस्ति। तस्यासन् विश्वरूपस्य शिरांसि 3 भारत, सोमपीठं सुरापीठ मन्नादमिति शुश्रुम। स एव हि ददौ भागं परोक्षमसुरान् प्रति, यजमानो वहद्भागं मातृस्नेहवशानुगः। स चायं विश्वरूपः देवेभ्यः उच्चस्वरेण मन्त्रमुच्चार्य भागं ददौ, पुनश्च उपांशुभावेन मन्त्रम् उच्चार्य असुरेभ्यः अपि भागं ददौ। इदं दृष्ट्वा इन्द्रः द्वेषम् अकरोत्। इयं कथा ब्राह्मणे नास्ति इति भागवतीयवचनेन ज्ञातं भवति। उभयत्र ब्राह्मणे भागवते चैतद् उपाख्यानं किञ्चिदेव प्रकारान्तरेण प्रसिद्धम् अस्ति। तेन भागवतीयमपि वचनम् अत्र सरलया गिरा सारल्येन अर्थेन च उपस्थाप्यते। 3-4 मूलपाठः। स यत् सोमपानमास ततः कपिञ्जलः समभवत्, तस्मात् स बभ्रुक इव बभ्रुरिव हि सोमो राजा। अथ यत् सुरापानमास ततः कलविङ्कः समभवत्, तस्मात् सोऽभिमाद्यत्क इव व्यदधत्, अभिमाद्यन्निव हि सुरां पीत्वा वदति। व्याख्या क्रियते
विश्वरूपस्य त्रिषु मुखेषु मध्ये यत् सोमपानाय मुखमासीत् ततः कपिञ्जलः पक्षी समभवत्। कपिञ्जल इत्यस्य किं तात्पर्यं? चातक पक्षी वर्तते। आचार्य यास्कः अस्य स्वरूपं वर्णयन् उक्तं यत् कपिञ्जल कपिरिव जीर्णः ईषत् पिङ्गलो वा, अर्थात् कपिञ्जलः बभ्रुवर्णमिव भवति, तथैव राजा सोमः अपि बभ्रुवर्ण इव। अनयोः वर्णसाम्यम् अत्र वर्णितमस्ति। एवमेव एतस्य मद्यपानाय सुरापानाय यत् मुखमासीत् ततः कलविङ्कः समभवत्। कलविङ्क शब्दस्य अर्थः मातृभाषायां गौरय्या पक्षी अस्ति। अयं पक्षी स्पष्टरूपेण न वदति इति सर्वैरेवानुभूयते। विरम्य विरम्य वदति। एतेन इदं सिद्धं भवति यश्च मद्यपः भवति सोऽपि मद्यपानानन्तरं स्पष्टं नैव वदति। अतः मद्यपानं कदापि न कर्तव्यम् इति शिक्षा अनेन ब्राह्मणवचनेन सम्प्राप्यते। इदानीं पञ्चमषष्ठमन्त्रयोः मूलपाठः अप्रस्तुवन्नेव तस्य व्याख्या सारल्येन क्रियते। विश्वरूपस्य त्रिषु मुखेषु यत् भोजनाय मुखम् आसीत् ततः तित्तिरिः पक्षी उत्पन्नो जातः। स चायं तित्तिरपक्षी बहुरूपवान् भवति। कथं? यतोहि बहुरूपात् अन्नभक्षकान् मुखात् सम्बभूव, अतः सोऽत्यन्तं बहुरूपवान् दृश्यते। अस्य पक्षिणः एकस्मिन् अंगे घृतस्तोका इव घृतबिन्दवः परिदृश्यन्ते, अर्थात् घृतबिन्दूनामिव चित्राणि दृश्यन्ते। तथैव एकस्मिन् अंगे मधुबिन्दूनामिव आकृतिः दृश्यते। इत्यत्र इदमेव परमं निदानं यत् अनेक बहुवर्णकानि बहुविधानि अन्नानि अनेन भक्षितानि, तेनैव अस्य पक्षे एतानि चित्रविचित्रचिह्नानि अवलोक्यन्ते। श्रीमद्भागवते पि एकं रहस्यम् अस्ति विषयेऽस्मिन् यत् ब्राह्मणभागे नास्ति। यागकाले विश्वरूपः सर्वत्र समेषु जीवेषु ब्रह्मदृष्टिभावेन असुरेभ्योऽपि भागं दत्तवान्। तेन रुष्टः इन्द्रः विश्वरूपं जघान। स एव हि ददौ भागं परोक्षमसुरान् प्रति यजमानो वहद्भागं मातृस्नेहवशानुगः। तद्देवहेलनं तस्य धर्मालीकं सुरेश्वरः आलक्ष्य तरसा भीतेस्तच्छीर्षाण्यच्छिनदृशा। एवं प्रकारेण स्वपुत्रवधम् इन्द्रेण जातम् इति विज्ञाय त्वष्टा चुक्रोध। एवं पुत्रशिरस्सु छिन्नेषु त्वष्टा असौ इन्द्रः मे पुत्रं विश्वरूपं बहुप्रकारकम् अवधीत् इति विज्ञाय क्रुद्धो भूत्वा इन्द्रेण विरहितम् एव सोमम् आजहरे। एवमेव स च सोमः यथा अपेन्द्रः प्रसूतः एवमेव प्रदानेऽपि अपेन्द्र एव इन्द्रेण विरहित एव अभूत्, अर्थात् स च सोमः सर्वथा इन्द्रभागरहितो जातः। सप्तमाष्टममन्त्रयोर्मूलपाठः इन्द्रो हवा ईक्षाञ्चक्रे इदं वै मा सोमादन्तर्यन्तीति स यथा बलीयान् अबलीयसः एवं अनुपहूत एव यो द्रोणकलशे शुक्र आस तं भक्षयाञ्चकार सहैनं जिहिंसुः स अस्य विश्वङ्गेव प्राणेभ्यो दुद्राव मुखाद्धैवास्य न दुद्रावाथ सर्वेभ्यो अन्येभ्यः प्राणेभ्यः अद्रवत् तत्तदः सौत्रामणितिष्ठिः तस्यां तद्व्याख्यायते यथैनं देवा अभिषज्यन्। एवं अस्य व्याख्या क्रियते। स च इन्द्रः विचारितवान् यदयन् त्वष्टा सोमात् मां पृथक् करोति तदा अस्माभिः समयेऽस्मिन् किं करणीयम् इति। तदा अनाहूतः सन्नपि इन्द्रः तत्र गत्वा बलात् द्रोणकलशगतं शुद्धं सोमरसं पपौ। यथा प्रबलः पुरुषः दुर्बलपुरुषस्य धनं बलात् अपहरति तथैव अनुपहूत एव द्रोणकलशे शोधितं सोमम् इन्द्रः अभक्षयत्। स च भक्षितः सोमः इन्द्राय पीडाम् अकरोत्। तेन इन्द्रस्य शरीराङ्गावयवेभ्यः नासादिमुख्यप्राणेभ्यः मुखव्यतिरिक्तेभ्यश्च सोमः प्रवहति स्म। करकन्ध्वादिपदार्थरूपेण स्थितेभ्यस्तेभ्यः सकाशात् सौत्रामणि इष्टिः सम्पन्ना। अन्ते च देवाः रुग्णस्य इन्द्रस्य चिकित्साम् अपि कृतवन्तः। अनन्तरम् एतत् सर्वं विज्ञाय त्वष्टा चुक्रोध।
यदयम् अनाहूतोऽपि आगत्य अत्र सोमं भक्षितवान् तस्मिन् समये स्वयमेव तुष्टा नष्टस्य यज्ञस्य उपचारं कृतवान् यज्ञहिंसा परिहारञ्च कृतवान् इति तात्पर्यम्। यो द्रोणकलशे शुक्रः सोमः परिशिष्टः आसीत् तमादाय प्रवर्तयामास अर्थात इंद्रशत्रुर्वर्धस्व इत्युच्चार्य हुतवान्। स च हुतः सोमः अग्निप्राप्ति समकाल एव पुरुषरूपेण संबभूव। अत्र केचित् कथयन्ति यत् प्रवर्तन सामर्थ्यात् अग्निम् अस्पृशन्नेव मध्ये संबभूव। स च संभवन् अग्नि सोमावेव भक्षयन् संबभूव। न केवलं जगत्कारणभूतौ तावेव अपितु लोके याः विद्याः यच्च यशः यच्च अदनीयम् अन्नं या च श्रीः तानि सर्वाणि अभिलक्ष्य भक्षयन् संबभूव। नवमदशं मन्त्रयोर्मूलपाठः। स यद्वर्तमानः समभवत् तस्माद् वृत्रोऽथ यदपात् समभवत् तस्मादहिस्तं धनुश्च दनायुश्च मातेव च पितेव च परिजहृतुः तस्माद् दानव इत्याहुः। अथ यदब्रवीत् इन्द्रशत्रुवर्धस्वेति तस्मादुहैनमिन्द्र एव जघानाथ यद्ध शश्वद्वक्षत इन्द्रस्य शत्रुर्वर्धस्वेति। अस्य व्याख्या क्रियते सवृत्रः वर्तमानः सर्वं व्याप्नुमन्नेव समभवत् तस्मात् तस्य वृत्र इति नाम आसीत् अर्थात् सर्वं व्याप्य वर्तते इति वृत्रः। अथ च यस्मात् पादरहितः सन् सम्भूतः तस्मात् सर्पणसाम्यात् अहिः इत्यपि तन्नाम आसीत्। एनं वृत्रं धनुश्च दनायुश्च मातृपितृस्थानीयो भूत्वा रक्षणाय परिजगृहतुः तस्मात् दानव इत्याहुः सर्वे जनाः। अत्र विवेचनेन एवं विज्ञायते यत् वृत्रस्य त्रीणि नामानि आसन् वृत्रः अहिः दानवश्चेति। अनन्तरं त्वष्टा होमकाले यद् अब्रवीत् इन्द्रशत्रुर्वर्धस्व अस्य इदं तात्पर्यं तावत् इन्द्रः शत्रुर्यस्य इति बहुव्रीहि समासं कृत्वा मन्त्रं प्रयुक्तवान्। कः प्रयुक्तवान्? त्वष्टा। अतः तं वृत्रम् इन्द्रो जघान। यदि असौ अन्तोदात्तजात् तत्पुरुषसमासेन वा इन्द्रस्य शत्रुः इति व्यस्तनिर्देशेन वा ब्रूयात् तदा निश्चितमेव स इन्द्रं हन्यात्। अस्य अयं भावः। बहुव्रीहि समासात् आद्युदात्तेन भाव्यं यस्य फलम् इन्द्रः वृत्रं हतवान्। यदि अत्र अन्तोदात्तः तत्पुरुषसमासेन स्यात् तदा नूनम् एव वृत्रेण इन्द्रो हन्यात् इति। अत्र केवलम् उच्चारणसमये त्वष्टुः स्वरापराधेन महान् अनर्थो जातः। अतो वेदमन्त्राः सावधानेन स्वराक्षरवर्णादि सम्यक् गुरुभिर्ज्ञातेनैव प्रयोक्तव्या इत्यपि अनेन निर्दिश्यते। एकादश-द्वादश मन्त्रयोर्मूलपाठः। अथ यदब्रवीत् वर्धस्वेति तस्मादुह स्मेषु मात्रमेव तिर्यं वर्धते इषु मात्रं प्राङ् सोमवैवारवं समुद्रं दधाव अपूर्वं स यावत् स आस सहैव तावत् अन्नास आस। अस्य व्याख्या क्रियते यदा त्वष्टा वर्धस्व इत्यब्रवीत् तत्र प्रयोगसामर्थ्यात् सवृत्रः इषु मात्रम् अर्थात् धनुषः सकाशात् बलात् प्रमुक्तेषु यावत् दूरं गच्छति तावन्मात्रं प्रतिक्षणम् उभय पार्श्वतः वर्धते। प्राङ् हि इषु मात्रम् अवर्धत अनन्तरञ्च प्राक् पश्चात् समुद्रावपि शरीरवृद्ध्या आच्छादितं कृतवान्। अथ च शरीरवर्धनानुरूपमेव तस्य भोजनेऽपि वृद्धिर्जाता। अतएव मूले उक्तं यावत् प्रवृद्धः आसः तावत् प्रवृद्धः अन्नभक्षकः एव अभूत्। तस्मै वृत्राय प्रातःकाले देवा भोजनं प्रयच्छन्ति स्म, मध्याह्ने मनुष्याः, अपराह्णे च पितरः भोजनं ददति स्म। त्रयोदश-चतुर्दश मन्त्रयोर्मूलपाठः। स वा इन्द्रस्तथैव नुत्तश्चरन् अग्निशोमा उपमन्त्रयाञ्चक्रे अग्निशोमो युवं वै ममस्थे युवयोरहमस्मि न युवयोरेष किञ्चन कम्म इमं दस्युं वर्धयथ उपमावर्तीथामिति तौ होचतुः किमावयोस्ततः स्यात् इति। ताभ्याम् एतमग्निशोमीय एकादशकपालं पुरोडाशं निर्वपत्। तस्मात्
अग्निशोमीय एकादश कपालः पुरोडाशो भवति। अस्य व्याख्या क्रियते। स इन्द्रः वृत्रशरीरवृद्धिक्रमानुसारेणैव वृत्तस्य दूरं यावत् अनुगमनं कृतवान्। तस्मिन्नेव क्रमे इन्द्रः वृत्रम् अनुगतौ अग्निशोमौ सादरम् आहूतवान्। आहूय अकथयत् यत् हे अग्निशोमौ भवन्तौ मम भवतः तथा च युवयोरहं भवामि। यथा अहं युवयोः तथा न एष वृत्रः। अयं वृत्रः युवयोः किमपि नास्ति। पुनः अमुं दस्युं कथं वर्धयथ? अतः अमुं परित्यज्य मां प्रति आगच्छतम्। एवं इन्द्रस्य निवेदनं श्रुत्वा तौ अग्निशोमौ ऊचतुः वृत्रवदननिर्गमात् आवयोः किं फलं लब्धं स्यात्? तदा इन्द्रो वदति यत् भवद्भ्याम् एकादशकपालं पुरोडाशं दास्यामि। देवा अपि स्वीकृतवन्तः। अतएव श्रौतयागे साम्प्रतमपि अग्निशोमाभ्याम् एकादशसु कपालेषु संस्कृतः पुरोडाशः एकादशकपालः पौर्णमासयागे दीयते। 15-16 मन्त्रयोर्मूलपाठः प्रस्तूयते। तावेनमुपाववृतुः तावनु सर्वे देवाः प्रेयुः सर्वा विद्याः सर्वं यशः सर्वम् अन्नाद्यं सर्वा श्रीः तेन इष्ट्वा इन्द्रः एतद् अभवत् यद् इन्द्रम् एष उ पौर्णमासस्य बन्धुः सयो हैव विद्वान् पौर्णमासेन यजते एतां हैव श्रियं गच्छेत्। तदेव खलु हतो वृत्रः स यथा दुर्विनी निष्पीत इव संबलीनः शिष्ये यथा निर्धूत सक्तुर्भस्त्रैव संबलीनः शिष्ये हनिष्यन्। अस्य व्याख्या क्रियते। तौ अग्निशोमौ इन्द्रस्य पार्श्वे आगतवन्तौ। आभ्यां सहैव सर्वेऽपि देवाः वृत्रमुखात् अन्तर्गताः ये च आसन् ते सर्वेऽपि आगताः। तथा वृत्रेण भक्षिता विद्या यशः अन्नं श्रेयश्च एताः सर्वा अपि इन्द्रं प्रति आगताः। एवं प्रकारेण पौर्णमासयागे अग्निशोमीय एकादशकपालपुरोडाशेन इष्ट्वा इदानीं परिदृश्यमानप्रकारम् इन्द्रस्य सर्वाधिपत्यम् अस्ति। अर्थात् अनेन एकादशकपालपुरोडाशप्रदानप्रभावेण पुनः इन्द्रः स्वर्गाधिपत्यं प्राप्तवान्। अत्र पौर्णमासयागे अग्निशोमीय एकादशकपालस्य महत्त्वं द्योतितं भवति। यः यजमानः एवं विद्वान् जानन् पौर्णमास्यां क्रियमाणेन अग्निशोमीयेन यजते अनुतिष्ठति स एताम् इन्द्रेणानुभूतां श्रियं तथाविधं यशोन्नञ्च प्राप्नोति। अथ तदानीमेव अग्निशोमादिदेवानां निर्गमनानन्तरम् एव वृत्रो हतः निष्पीतो धृतिरिव चर्मनिर्मितपात्रमिव स यथा संकुचितकुक्षिरिति एवं भूमौ अवशयिष्ट। अर्थात निर्धूत सक्तुका भस्रा चर्ममयी संवलीना तद्वत् शेते। कुक्षिगतानां सक्तुस्थानीयानां देवानां उदकस्थानीयानां अस्रिगादीनाञ्च स्रावात् सवृत्रः हतः। एवं शयानं वृत्रं हन्तुम् इच्छया इन्द्रः शीघ्रम् आजगाम। अस्मिन् पत्रे शतपथब्राह्मणस्य परिचयः महत्त्वञ्चेति विषयम् आदाय शतपथशब्दस्य व्युत्पत्तिपुरस्सरं ब्राह्मणानां विषयाः अपि यथायथं मया प्रतिपादिताः। हेतुर्निर्वचनं निन्दा प्रशंसा संशयो विधिः। एवं प्रकारेण ये च विषयाः ब्राह्मणग्रन्थानां सन्ति ते च सर्वे विषयाः अत्र सारल्येन संक्षेपेण साररूपेण वा वर्णिताः सन्ति। एवं च उपाख्यानस्य अन्तर्भावः कुत्र जायते इत्यपि मया उक्तम्। उपाख्यानविषये अन्यानि कानि उपाख्यानानि प्रसिद्धानि सन्ति तेषाम् उपाख्यानानां नामानि अपि यथायथं सारल्येन मया प्रस्तुतानि सन्ति। अथ च विश्वरूपवध आख्यायिका विषये शतपथब्राह्मणे कश्चन तादृशः संकेतः यन्नास्ति तस्यापि संकेतः श्रीमद्भागवतीयवचनेन मयात्र प्रस्तुतम्। ये केचन अंशाः
शतपथब्राह्मणे नोक्ताः तेऽपि अंशाः भागवतबलेन अत्र मया प्रस्तुताः। जानन्त्येव भवन्तः सायणभाष्यमपि अत्र कठिनं, परञ्च सायणभाष्यस्यापि सारः नवनीतरूपेण भवतां सौकर्यार्थं मया यथा बुद्धिबलोदयम् अत्र प्रस्तुतम् इति। धन्यवादः। नमस्कारः।